देवी प्रपन्नार्ति हरे प्रसीद। प्रसीद मातर जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वम्। त्वमीश्वरी देवी चराचरस्य। वार्तावली दर्शकत्वेन विद्यमानाः देवी स्वरूपाः मातृकल्पाः भगिनीतुल्याः च वार्तावली वीक्षिकाः अन्ताराष्ट्रिय महिला दिवसावसरे प्रसार्यमाणे विशिष्टे अंके तत्र भवतीनां प्रणामाञ्जलि पुरस्सरं स्वागतं करोमि। एषः अहं गवीश द्विवेदी। जगतः सृष्टिकर्तॄणां नारीणां सम्मानने अहं लता वशिष्ठ अपि नौमि अथ सर्वेषामपि प्रियदर्शकानां स्वागतं करोमि। दर्शकाः, जानीमः एव वयं यत् भारतभुवि आस्माकीनेन सभ्य समाजेन नार्यः सन्ततं पूजिताः वन्दिताः च। सत्यं, नारी यतः विविध स्वरूपेषु स्वकं दायित्वं निभालयन्ति परार्थाय जीवति। माता भवतु पुत्री वा, भगिनी भवतु भार्या वा, स्वधर्मम् आचरति असौ सर्वदा। अतः खलु भारतीयं साहित्यं नारी वैभव संवलितं दृश्यते। ततः नाम संस्कृत वाङ्मयात् एव चितमेतत् सुभाषितम् इह आस्वादयामः। पूजनीया महाभागाः पुण्याश्च गृहदीप्तयः स्त्रियः श्रेयो गृहस्योक्ताः तस्माद्रक्ष्या विशेषतः। घर को उज्जवल करने वाली और पवित्र आचरण वाली स्त्रियां विशेष सत्कार के योग्य हैं। इन्हें गृहलक्ष्मी कहा गया है, अतः इनकी विशेष रूप से रक्षा करनी चाहिए। Women who brighten the home and possess pure conduct are worthy of special respect. They are referred to as Griha Lakshmi. Therefore, they should be specially protected. शोभनं सुभाषितम्। अतः परं कार्यक्रमम् अग्रे सारयामः। अथ प्रस्तुमः ज्ञानवर्धकं किंच प्रवाह स्वर संवलितं प्रवाहि वार्ता क्रमम्। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या ऐषमः अन्ताराष्ट्रिय महिला दिवसावसरे महिलाभ्यः प्रकाशितवती शुभकामनाः। दिल्ली स्थिते विज्ञान भवने नारी शक्ति द्वारा विकसित भारतम् इति विषयाधृतस्य राष्ट्रीय सम्मेलनस्य कृतवती असौ अध्यक्षताम्। प्रधानमंत्री मोदी अन्ताराष्ट्रिय महिला दिवसमालक्ष्य नारी शक्तिं प्रणम्य महिलाभ्यः समर्पितवान् जनसञ्चार माध्यमलेखानां सञ्चालनदायित्वम्। विविध क्षेत्रीयाः महिलाः तत्र स्वीयोपलब्धीः प्रकाशितवत्यः। गुजरात प्रवासे च असौ नवसारी इत्यत्र लखपति दीदी इत्येताभिः महिलाभिः सकृतवान् संवादम्। प्रधानमंत्री नरेंद्र मोदी अर्थसंकल्प प्रस्तुतेः परं दृश्य श्रव्य माध्यमेन आयोजितेषु उपवेशनेषु सहभागितां कृतवान्। सूक्ष्म लघु मध्यमोद्यम क्षेत्राणि सुदृढानि कर्तुम् उपस्थापितवान् तदीयं संकल्पम्। वृत्तिविषयकम् उपवेशनमपि सम्बोधितवान् प्रधानमंत्री। लोकसभाध्यक्षः ओम बिड़ला इत्येषः संविधानसभा निर्मितिक्रमे महिला सदस्यानां भूमिकाधृतां प्रदर्शनीम् उद्घाटितवान्। महिला दिवसावसरे संसद भवन परिसरे आयोजितं गता एषा प्रदर्शनी। केंद्रीय गृहमंत्री अमित शाहः भाषा प्रकरणमालक्ष्य तमिलनाडु राज्यस्य मुख्यमन्त्रिणं स्टालिन् इत्येतम् आक्षिप्तवान्। चिकित्साभियान्त्रिकी प्रभृति पाठ्यक्रमाणां शिक्षां तमिलभाषायां प्रदातुम् उक्तवान् असौ। केंद्रीय मंत्रिमंडलीय उपवेशने प्रशासनेन उत्तराखंड राज्ये परियोजनायाः अन्तर्गतं सुदीर्घ रज्जुमार्गद्वयम् अनुमतम्। केंद्रीय मन्त्री अश्विनी वैष्णवः संसूचितवान् यत् सोनप्रयागतः केदारनाथ धाम पर्यन्तम् अथ गोविन्दघाट इत्यतः हेमकुण्ड साहिब पर्यन्तं निर्मास्यते रोपवे इति रज्जुमार्गे। स्वास्थ्यदृशा पशुधनं सुरक्षितं कर्तुं समारब्धं भवेत् सूच्यौषधाभियानम्। व्याकरण दर्शनस्य सुप्रतिष्ठितस्य भर्तृहरि विरचितस्य वाक्यपदीय ग्रन्थस्य पदकाण्डमाश्रित्य 10 दिवसीयायाः राष्ट्रीय कार्यशालायाः समारम्भः दिल्ल्याम् अभवत्। दिल्ली विश्वविद्यालयस्य संस्कृत विभागेन भारतीय दार्शनिकानुसन्धान परिषदः सहयोगेन एतस्याः कार्यशालायाः आयोजनं क्रियमाणम्। समग्र देशतः मूर्धन्याः विद्वांसः, प्राध्यापकाः, शोधार्थिनः च तत्र सन्ति उपस्थिताः। भारतस्य प्रणव वेंकटेशः विजितवान् कनिष्ठवर्गीयां विश्वशत्रुञ्जय प्रतियोगितां। प्रणवः एकादशे अन्तिमे च स्पर्धाक्रमे स्लोवेनिया दलस्य मेटिक लेवेरेन्सिक इत्येतं पराजित्य विजयश्रियम् अवाप्तवान्।
चैम्पियन्स् ट्रॉफी इत्येतस्याः क्रिकेट् प्रतियोगितायाः निर्णायकस्पर्धायां भारतेन समं क्रीडेत् न्यूजीलैण्ड् दलम्। रोमाञ्चयुतायां निर्णायकस्पर्धायां स्यात् सर्वेषामपि दृष्टिः। प्रवाहः तु जीवने अत्यावश्यकः भवति। यदि जीवने प्रवाहः न स्यात् तर्हि जीवने आनन्दः अपि न स्यात्। एतदपि सत्यमेव। दर्शकाः, जीवने नारीणां माहात्म्यम् अस्माभिः तु प्रतिपदं स्मर्तव्यम्। अस्माकं प्रधानमन्त्रीवर्यः अपि एतस्मिन् क्रमे अग्रगण्यः अस्ति। ऐषमः अपि मन की बात इत्येतस्मिन् कार्यक्रमे प्रधानमन्त्री देवीं स्मरन् पुराणश्लोकम् उद्धृतवान् आसीत्। तद्यथा वेद्याः समस्तास्तव देवी भेदाः स्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत् का ते स्तुतिः स्तव्यपरा परोक्तिः। वस्तुतः भव्य भारतस्य वैभववर्धनक्रमे देवी स्वरूपाणां महिलानां भूमिका अनिर्वचनीया एव। अतः महिला माहात्म्याधृतम् एव वृत्तमस्ति अत्र प्रस्तूयमानम्। ऋषिमुनीनां यज्ञभूमिः तीर्थराजः, तपस्विनां तपोभूमिः विद्याभूमिः च तीर्थराजः प्रयागः, यत्र पुराकालतः एव अध्यात्मविद्यायाः प्रखरप्रवाहः दृष्टिङ्गतः। सनातनसंस्कृतेः धर्मास्थायाः च समागमस्य महोत्सवः महाकुम्भः श्रद्धाभावनया तीर्थराजे प्रयागे सद्य एव सम्पन्नताङ्गतः। दिव्यः भव्यः च महाकुम्भ महोत्सवः एषः न केवलं सनातनधर्मस्य महोत्सवत्वेनैव सर्वथा सिद्धः, प्रत्युत सनातनसंस्कृतौ नारीशक्तेः अद्वितीयभूमिकायाः समानतायाः प्रतीकत्वेनापि सविशेषं सिद्धताङ्गतः। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः। वैदिककालतः एव देवी शक्ति साहस संबलादीनाम् अप्रतिमोदाहरण प्रस्तोत्र्याः कस्यापि परिवार समाज राष्ट्रस्य आधारत्वेन वर्णितङ्गतायाः नारीशक्तेः विविधं स्वरूपं स्वाभिमान पुरस्सरं प्रतिपदं प्रयागराजे अवलोकितङ्गतम्। हमारे यहाँ स्त्री को शक्ति स्वरूपा माना गया है। या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। महिला शक्ति कहीं भी आगे आ सकती है क्योंकि उसके अंदर एक अलग गुण है, वो शक्ति है, ऑलरेडी एक शक्ति का स्वरूप है। और शिव ने भी हमेशा महाशक्ति को आगे किया है। तो हम सब लोग मिलके ये कार्य कर रहे हैं, तो पुरुष हैं महिलाएं हैं, मिलके सनातन धर्म को आगे लेके जा रहे हैं। यम यम कामये तम तम उग्रम करोमि, अहम राष्ट्री संगमनी वसूनाम इत्यादि वेदोक्त वचनेषु वर्णिता सकल सामर्थ्य युक्ता राष्ट्रस्य समृद्धि प्रतीक भूता नारी महाकुंभे अपि सुरक्षा समृद्धि प्रतीकत्वेन स्वीयम् अद्भुतं वर्चस्वं प्रदर्शितवती। इतना बड़ा ऊंचा सम्मान हमारे सनातन में स्त्री का है। और जब वो विदुषी होती है, जब वो वैरागन बनती है, जब वो कृष्ण भक्ति में तन्मय होती है, जब वो तत्व के बोध को प्राप्त होती है, तो वो मैत्री बनकर, गार्गी बनकर, अम्पाला बनकर, लोपा मुद्रा बनकर, मंदालसा होकर, शुद्धोषी बुद्धोषी निरंजनोषी संसार माया पर वर्जतोषी संसार स्वप्नम त्यज मोह निद्रा मंदालसा वाक्यमुवाच पुत्रम। सनातन धर्मस्य बृहत्तमे धार्मिक महोत्सवे महाकुंभे धर्मः स्यात् कर्म वा जलं स्यात् स्थलं वा सर्वेषु अपि क्षेत्रेषु सविशेषं नेतृत्वं समाचर्य महिलाः नैजं विविध शक्ति समन्वितं नारी स्वरूप माहात्म्यं साधिकारं साभिमानं स्वाभिमानं च प्रस्तुतवत्यः। यदर्थं सनातन ग्रन्थः वर्णयति नारी त्रैलोक्य जननी, नारी त्रैलोक्य रूपिणी, नारी त्रिभुवनाधारा, नारी शक्ति स्वरूपिणी। लता वशिष्ठः, वार्तावली वृत्तम, डीडी न्यूज़। चन्द्र सूर्याग्निलोचने शैल
शैलवासे शुभे माता कालिकायै नमोस्तुते शैलवासे शुभे माता कालिकायै नमोस्तुते। नमस्तस्यै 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 नमो नमः। नारी महात्म्यम् अथ तासाम् अग्रणी भूमिकाम् अभिज्ञाय अधुना क्रमः आसन्नः संवादक्रमस्य। एतदर्थम् अग्रे सरामः अथ प्रस्तुमः वार्तावल्याः चिरपरिचितं त्रिज्याख्यं संवादप्रभागम्। आम्, कया विदुष्या च सह भवती तत्र साधितवती अध्यन्तरजालीयं संवादम् इत्येतत् जानीमः तत्रैव। नमस्कारः। अन्ताराष्ट्रियं महिला दिवसमुपलक्ष्य समायोज्यमाने एतस्मिन् विशिष्टे संवादक्रमे सनातनग्रन्थेषु भारतीयसंस्कृत्यां नारीणां कथं विविधं स्वरूपं वर्णितमस्ति इति विषये विशिष्टं संवादं कर्तुम् अद्य अस्माभिः सह विराजते वेदविदुषी कवयित्री डॉक्टर प्रतिभा पुरन्धिः। नमस्कारः महोदये। वार्तावली कार्यक्रमे भवत्याः हार्दिकं स्वागतं करोमि। धन्यवादः महोदये। तत्र सनातनग्रन्थेषु महिलानां कृते अनेकेषां शब्दानां प्रयोगः प्राप्नोति। तेषु एव शब्देषु साम्प्रतमपि कतिपय शब्दाः सन्ति येषां प्रयोगः साम्प्रतिके समाजे अपि तत्र प्राप्नोति, यथा महिला, नारी, विदुषी इत्यादयः शब्दाः सन्ति। अनेके अन्येपि शब्दाः सन्ति। तेषां शब्दानाम् अत्र किं तात्पर्यम् अस्ति इति ज्ञातुम् इच्छामि। सर्वप्रथमं यस्यां भूतं समभवत् यस्यां विश्वमिदं जगत् तामद्य गाथां गास्यामि या स्त्रीणाम् उत्तमं यशः। अंतर्राष्ट्रीय महिला दिवसे सर्वाभ्यः महिलाभ्यः भूरिशः वर्धापनानि। सर्वेभ्यः नमो नमः। प्राचीन कालादेव समस्ते संस्कृत वाङ्मये वैदिक वाङ्मये नारीणां वर्चस्वं, नारीणां कृते, महिलानां कृते अनेकानि संबोधनानि प्राप्यन्ते, यथा ईडा, सरस्वती, भारती, पुण्यगंधा, अनुमति, अदिति, सिनीवाली। अनेके मंत्राः सन्ति। स्योनासी, सुषदासी, क्षत्रस्य योनिरसि, भूमिरसि, अदितिरसि, विश्वछाया इत्यादिकं वर्णं प्राप्यते। अवस्रष्टा, परापत, सर्वे ब्रह्म संस्थिते तच्छा मित्रान् प्रपद्यस्व मामीशां कंचनोच्छिषः। अनेकं वर्णनं तत्र प्राप्यते नारीणां कृते, महिलानां कृते। विदुषी सर्वेषां शास्त्राणां ज्ञानं तस्याः वर्तते, सा पारंगता वर्तते, विदुषी वर्तते। महिला शब्दस्य विदुषी महिला महीयते, पूज्यते सर्वेषु। तर्हि महिला वर्तते। नारी नेतृत्वं करोति। पुरन्धी आब्रह्मण ब्राह्मणे इति राष्ट्रीय प्रार्थनायामपि उक्तं पुरन्धिर्योषा। तत्र पुरन्धी उच्यते, पुरं दधाति। अनेका गुणाः यासु सन्ति, सा पुरन्धी वर्तते। तो नेतृत्वस्य तु कृतमस्ति, स्त्री ब्रह्मा बभूविथ। अस्तु महोदये। तर्हि तत्र सनातनग्रन्थेषु भारतीयसंस्कृत्यां तत्र महिलानां कृते अथवा महिलानां कथं स्वरूपं भवती पश्यति, अथ ताः महिलाः साम्प्रतिके समाजे कथं प्रेरणास्रोतत्वेन भवितुम् अर्हन्ति इत्यपि कृपया प्रकाशयतु। संस्कृत वाङ्मये नारी सर्वेषु क्षेत्रेषु वर्चस्वं प्राप्नोति। उपदेशिका अपि अस्ति, अध्यापिका अपि अस्ति, न्यायकर्मणि अपि प्रवृत्ता, कर्मकाण्ड तत्परा अपि दृश्यते। अम्बितमे, नदीतमे, देवीतमे, सरस्वती सर्वं करोति। पश्चादपि महाभारते, रामायण काले अपि नारेः रूपं, नारेः महिमा दृश्यते। तत्र मदालसा आसीत्, मदालसायाः नाम श्रूयते। सा मदालसा माता आसीत्। यथा इच्छत् तथैव पुत्राणाम् उत्पत्तिम् अकरोत्। प्रथमः पुत्रः अभवत् विक्रांत सुबाहु अरिमर्दनः। सा उपदेशं करोति स्म। सा शुद्धोऽसि, भूतोऽसि, संसार माया परिवर्जितोऽसि। तो त्रयः पुत्राः वैराग्यं प्रापुः।
तो राजा ऋतुध्वजः कथयति राज्यं कः सञ्चालयिष्यति अस्माकं पश्चात् तर्हि कथयति मा चिन्ता कर्तव्या तर्हि सा अनर्थं पुत्रं अजनयत् और सः वैराग्यं न अधिकृतवान् सा राजा गुणभूषिता आसीत् और राज्यं गृहीतवान् तो एवं भूताः महिला आसन् दुर्गावती किरणमयी लक्ष्मीबाई सुलभा युवावस्थायामेव भगवावेशं धारितवती गार्गी विदुषां समक्षं गतवती और तत्र शास्त्रार्थम् अकरोत् मैत्रेयी सीता शकुन्तला सर्वाः नार्यः अस्माकं भारतीयइतिहासे बभूवुः सत्यं महोदये तत्र सनातनग्रन्थे तत्र वेदे अपि उक्तमस्ति यं यं कामये तं तं उग्रं करोमि यथा कामनां करोमि तथैव अहं तत् सर्वमपि प्राप्तुं शक्नोति इति महोदये भवती कन्या गुरुकुलमपि सञ्चालयति तत्र समाजे कथं कन्या गुरुकुलानां तत्र आवश्यकता भवति आवश्यकतां पश्यति अथ समाजस्य उत्थानाय ताः कन्या गुरुकुलात् अधीत्य कथं कन्याः महिलाः वा समाजस्य उत्थानाय कार्यं कर्तुं शक्नुवन्ति तेषां किं योगदानं भवती पश्यति सर्वसामर्थ्यं वर्तते नारीषु मम इच्छा आसीत् यत् एकः गुरुकुलः अत्र भवेत् जम्मू कश्मीरे यत् कन्यानां समुचितं निर्देशनं स्यात् अत्र कन्याः विषयान् अपि पठेयुः और प्राचीन विषयान् अपि पठेयुः तो अतएव अत्र सर्वमेव शिक्षणम् अत्र दीयते महिलानां शक्तीकरणदिशि कन्या गुरुकुलानां भवती कथं योगदानम् आवश्यकतां वा पश्यति सशक्तः तु करणीयः अस्माभिः यथा कलानाम् अतिरिक्तं विद्यानाम् अतिरिक्तम् अस्माभिः अत्र व्यायाम इत्यादिकं प्राणायाम इत्यादिकं शस्त्रास्त्रसञ्चालनम् अपि शिक्ष्यते तेन नारीणां मनोबलम् आत्मिकबलम् अपि शारीरिकबलम् अपि वर्धेत गुरुकुलात् अधीत्य समग्र विकासः भवति कन्यानां समग्रः विकासः भवति समाजे अपि तासां योगदानम् अत्यधिकं भवितुम् अर्हति अत्यधिकम् अस्ति और आवश्यकमपि अस्ति महिलानां शक्तीकरणदृशा सनातनग्रन्थे कं तत् महत्वपूर्णः कः तत्र महत्वपूर्णः सन्देशः भविष्यति यत् अद्य महिलादिवसावसरे भवती प्रदातुम् इच्छति मया प्रागेव उक्तम् आसीत् अवस्रष्टा परापत शरव्ये ब्रह्म संशिते गच्छामित्रान् प्रपद्यस्व मामीशां कञ्चनोच्छिषः अद्य नारी गृहेऽपि बहिरपि सर्वत्रैव स्वीयं दायित्वं नैपुण्येन आवहति मार्गं तु कठिनं कण्टकाकीर्णं स्यात् अनेकाः समस्याः चुनौतयः स्युः परं महिलाः सङ्कल्पं कुर्युः अहमपि ईश्वरमपि प्रार्थये ताः सर्वत्र सफलाः विजयिन्यः सशक्ताः तेजस्विन्यः यशस्विन्यः और पुनः स्त्री ब्रह्मा पुरंधिर्योषा पुरंधि स्थानं प्राप्नुयुः ज्योतिष्मती त्वं भारतभूमि जनहृदयेषु आनन्दवर्षिणी भव त्वदीय ज्योतिषा भारतमहिले भवे दीप्तं निखिलं विश्वम् इति कामये आम् तर्हि प्रेरणा स्रोतत्वेन यथा सनातनग्रन्थेषु महिलानां वर्णनं प्राप्नोति गच्छ एक अपि शत्रु एवं न भवेत् यत् तव तेजस्विनी दृष्ट्या दग्धा न भवेत् सर्वत्रैव विजयिनी भव त्वं सर्वत्रैव विजयिनी भव अस्तु अस्तु महोदये अन्ते तावत् भवती यतोहि कवयित्री अस्ति अद्य महिला दिवसम् उपलक्ष्य कथं भवती नारी विषयिणीं कवितां श्रावयिष्यति एका कविता मया प्रागेव विरचिता आसीत् भ्रूण हत्याम् अधिकृत्य श्रावयतु कृपया मातः न मां विनाशय कुलदीपिका भविष्ये कलिकां न मां विमर्दय पुष्पायिता भविष्ये मातः न मां विनाशय तीक्ष्णाभिसूचिकाभिः चित्तं प्रकम्पते मे नो मृत्यवे प्रदेहि रक्षां विधेहि अम्ब मे उदराशया त्वदीयात् प्रसूता सुतां भविष्ये कलिकां न मां विमर्दय पुष्पायिता भविष्ये पादौ निजोधरायां धर्तुं द्रुतं समीहे जगतो विलास जातं द्रष्टुं ममाम्ब याचे मातः तवाङ्कशय्यां
सौख्यप्रदां प्रतीक्षे कलिकां न मां विमर्दय पुष्पायिता भविष्ये मातः न मां विनाशय कुलदीपिका भविष्ये कलिकां न मां विमर्दय पुष्पायिता भविष्ये। अन्ते तावत् किमपि अत्र सन्देशम् उत किमपि वक्तुम् इच्छति महिलाभ्यः कृते? सर्वाः सर्वत्र विजयिन्यः भवेयुः इति। अस्तु महोदये, तर्हि सनातनग्रन्थेषु तत्र भारतीयसंस्कृतौ महिलानां कृते समेषाम् अधिकाराणां तत्र वर्णनं प्राप्नोति। यथा महिलाः युद्धकलायां निपुणाः आसन्, तथैव महिलाः गृहकलायाम् अनेकेषां शिक्षाधिकारः अपि तत्र वर्णितः अस्ति। तदत्र भवत्या सविस्तरम् अत्र प्रकाशितं। भवत्या अत्र समयः अपि प्रदत्तः। भूरिशः भवत्यै धन्यवादाः। नमस्कारः महोदय। सर्वेभ्यः सर्वाभ्यः भूरिशः धन्यवादः। शोभनः संवादः। विविधविषयाः ज्ञाताः अस्माभिः अनेन संवादविशेषेण। पुनरपि धन्यवादाः अतिथिवर्यायै। नूनं वार्तावल्याः प्रस्तुतिक्रमे तावत् अधुना कालः अस्ति सङ्गीतप्रस्तुतेः। एतदर्थमेव सृष्टः अस्ति संस्कृतसङ्गीतनिर्झरीक्रमः। उचितमेव। दर्शकाः पश्यन्तु संस्कृतसंवलितां मधुरप्रस्तुतिम् इमाम्। दुर्गे परेशि शुभदेशि परात् परेशि वन्दे महेशदयिते करुणार्णवेशि स्तुत्ये स्वधे सकलतापहरे सुरेशि कृष्णस्तुते कुरु कृपां ललिते अखिलेशि दिव्येनुते श्रुतिशतैर्विमले भवेशि कन्दर्पदारशतसुन्दरि माधवेशि मेधे गिरीशतनये नियते शिवेशि कृष्णस्तुते कुरु कृपां ललितेऽखिलेशि रासेश्वरे प्रणततापहरे कुलेशि धर्मप्रिये भयहरे वरदाग्रगेशि वादेवते विधिनुते कमलासनेशि। सुमधुरा प्रस्तुतिः। दर्शकाः, वार्तावल्याः अङ्कः तु अधुना अवसानवेलां सम्प्राप्तः अस्ति। भवतः सर्वान् वयम् एतदवसरे प्रार्थयामहे यत् वार्तावली कार्यक्रमविषये स्वीयाभिप्रायान् प्रतिस्पन्दनानि वा प्रदर्शितेषु सङ्केतस्थलेषु अवश्यं प्रेषयन्तु। यतः भवतां प्रतिस्पन्दनानि अस्माकं मनांसि प्रेरयन्ति अथ नूतनं कर्तुं दिशः प्रदर्शयन्ति। प्रियाः दर्शकाः, परिवर्तमानवातावरणे स्वस्थैः भाव्यं भवद्भिः सर्वैरपि इति निवेदयन्तः कालानुगुणम् अत्रैव विरमामः। कार्तज्ञं च विनिवेद्य पुनरपि मातृशक्तिं संस्मृत्य यथाशीघ्रं पुनरागन्तुं प्रयामः वयं। नमो नमः। कृष्णस्तुते कुरु कृपां ललितेऽखिलेशि मोक्षे स्थिरे त्रिपुरसुन्दरि पाटलेशि माहेश्वरी त्रिनयने प्रबले मखेशि तृष्णे तरङ्गिणि बले गतिदे ध्रुवेशि कृष्णस्तुते कुरु कृपां ललितेऽखिलेशि विश्वम्भरे सकलदे विदिते जयेशि विन्ध्यस्थिते शशिमुखि क्षणदे दयेशि मातः सरोजनयने रसिके स्मरेशि कृष्णस्तुते कुरु कृपां ललितेऽखिलेशि कृष्णस्तुते कुरु कृपां